व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति अमुपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति अमुपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य चतुर्थाध्यायस्य द्वितीयपादस्य तत्रापि अव्ययात्यप इति सूत्रस्य व्याख्यानं चलति। अव्यात्यप इति सूत्रस्य व्याख्यानं पूर्वदिने आयस्थानेभ्यः इति वार्तिकं यावत् जातमासीत्। तस्मादेव स्थानात् अत्र पुनः विचारः प्रारभ्यते। अनन्तरं जनपदतदवध्योश्च इति सूत्रविषयेपि विचारः भवति। यथा पूर्वमुक्तमासीत् आयस्थानं यद्वर्तते तद्वाचकेभ्यः शब्देभ्यः ठक् प्रत्ययः भवति। छ प्रत्ययं परत्वात् प्रवाद्य। परत्व विषये सर्वेपि जानन्ति यत्र विप्रतिषेधे परं कार्यं भवति। विप्रतिषेधो नाम अन्यत्रान्यत्र लब्धावकाशयोः एकस्मिन् युगपत् प्रवृत्तिः तुल्यबलविरोधः स एव विप्रतिषेधः। अत्र ठक् इति प्रत्ययस्य अवकाशः भवति शुल्क शब्दः, गुल्म शब्दः। अत्र शुक्ले भवं शौल्किकं, गुल्मे भवं गौल्मिकम् इति प्रयोगः ठक् प्रत्यये कृते सति एवं भूताः प्रयोगाः सिद्ध्यन्ति। छ प्रत्ययस्य अवकाशः वृद्धा च इति सूत्रेण छ प्रत्ययः भवति। तस्य अवकाशः शालीयः मालीयः इति पूर्वमेव कथितः। एवं भूतः अत्र ठक् प्रत्ययः शौल्किकं गौल्मिकम् इत्यत्र छ प्रत्ययश्च शालीयः मालीयः इत्यत्र च उभयोः प्रत्यययोः चरितार्थता वर्तते। अतः अत्र अन्यत्र लब्धावकाशत्वं ठक् छ प्रत्यययोः भवति। तेन अत्र विप्रतिषेधः आयाति। अत्र आपण शब्दात् उभयोः प्राप्तिर्भवति। आयस्थानेभ्यः अत्र ठक् प्रत्ययस्य प्राप्तिः वर्तते, छ प्रत्ययस्य प्राप्तिः वर्तते। तत्र ठक् प्रत्ययः छ प्रत्ययं परत्वात् प्रवाद्य अत्र प्रवर्तते। तेन अत्र ठक् प्रत्यये सति आपणिकम् इति रूपं जायते। तो एवं विचारः एतस्मिन् वार्तिके पूर्वदिने कथ्यः आसीत्। अद्य तावत् अन्यद् वार्तिकं वर्तते विद्यायोनि सम्बन्धेभ्यो भूय इति। तत्र वार्तिकमपि वर्तते। एतद् वार्तिकम् अत्र उक्तमस्ति। अथ च अत्र एतस्मिन् विषये अत्र एवमपि अस्ति यत् एतत् सूत्रमपि तथैव वर्तते। एतादृशं सूत्रमपि वर्तते विद्यायोनि सम्बन्धेभ्यो भूय। तत्र एतत् वार्तिकमपि आयातम् एवं भूतम् एतत् सूत्रमपि आयातम्।
अनेन वार्तिककारः सूत्रकारः किं वाञ्छति इति पूर्वं तत्र विचारणीयमस्ति। अत्र विद्यायोनि सम्बन्धे विभुः इति वार्तिकेन एतत् सूत्रं स्मार्यते वार्तिककारेण यद् विद्यायोनि सम्बन्धे वि इति छ प्रत्ययं परत्वात् प्रबाध्य भूय प्रत्ययः भवति इति एतस्य वार्तिकस्य आशयः। अतएव अत्र भाष्यकारः कथयति विद्यायोनि सम्बन्धे वि छात् भवति विप्रतिषेधे अर्थात् छकारं परत्वात् प्रबाध्य अत्र भूय प्रत्ययः भवति। यथा उपाध्याय शब्दः वर्तते पितामह शब्द वर्तते। उपाध्याय शब्दः विद्यावंशस्य सूचकः अथ च पितामह शब्दः योनिवंशस्य सूचकः। अत्र उपाध्याय इति शब्दात् पितामह इति शब्दात् अत्र छ प्रत्ययस्य प्राप्तिः क्षम्यताम् अत्र उपाध्याय शब्दात् पितामह शब्दात् विद्यायोनि सम्बन्धे व्योभूय इति सूत्रेण भूय प्रत्ययः चरितार्थः। एवं शालीयः मालीयः इत्यत्र वृद्धाच्छ इति सूत्रेण प्राप्तः यः छ प्रत्ययः स चरितार्थः है। किन्तु आचार्य शब्दः वर्तते मातुः शब्दः वर्तते। तो आचार्य शब्दात् अत्र विद्या वंश संबंधात् अत्र भूय प्रत्ययस्य प्राप्तिः अथ च योनि संबंधस्य शब्दात् मातुः शब्दात् भूय प्रत्ययस्य प्राप्तिः अथ च मातुः शब्दस्य आचार्य शब्दस्य च वृद्धत्वात् वृद्धाच्छ सूत्रेण छ प्रत्ययस्य प्राप्तिः। अतः अन्यत्र लब्धावकाशत्वम् अत्र छ भूय प्रत्यययोः वर्तते। आपण मातुल इत्यत्र उभयोः प्राप्तिः अतः अत्र परत्वात् भूय प्रत्ययेन छ प्रत्ययस्य बाधा भवति। फलतः भूय प्रत्यय विधानेन अत्र आचार्यकं मातुलकम् एवं भूतानां प्रयोगाणां सिद्धिः अत्र भवति। अग्रे तावत् वार्तिकं भवति ऋतष्ठञ्। ऋतष्ठञ् इति सूत्रमपि अत्र स्मारयति। अत्र वार्तिककारः भाष्यकारश्च उभौ अपि कथयतः यत् ऋतष्ठञ् इति विहितः यः ठञ् प्रत्ययः सोऽपि वृद्धाच्छ इति सूत्रेण प्राप्तस्य छ प्रत्ययस्य परत्वात् बाधकः भवति। अत्रापि प्रदर्श्यते कथं विप्रतिषेधः कुत्र च उभयोः प्राप्तिः। तत्रोच्यते अत्र ऋतष्ठञ् इति सूत्रेण ठञ् प्रत्ययस्य विधानं हौत्रिकं स्वाश्रिकम् इत्यत्र जातम्। अत्र होत्रि शब्दात् स्वश्री इति शब्दात् अत्र ठञ् प्रत्यये कृते सति आदिवृद्धौ सत्यम्। अत्र ठ इत्यस्य स्थाने क इति सुतान्तात् क इति सूत्रेण क इत्यादेशे हौत्रिकं स्वाश्रिकम् इति रूपसिद्धिः भवति। छ प्रत्ययस्य अवकाशात् शालीयः तदीयः शालीयः मालीयः इति वर्तत एव। अत्र शास्त्री शब्दात् भ्रातृ शब्दात् उभयोः प्राप्तिः भवति। अत्र क्षम्यतां शस्त्री शब्दात् भ्रातृ शब्दात् उभयोः प्राप्तिर्भवति। अत्र उभयोः प्राप्तयोः प्रत्यययोः मध्ये अत्र परत्वात् अत्र ठञ् प्रत्यये कृते सति ठ इत्यस्य स्थाने क इति आदेशे आदिवृद्धौ सत्यां शास्त्रिकं भ्रातृकम् इति रूपद्वयस्य अत्र सिद्धिः जायते। अत्र शंसधातोः अत्र शंसि क्षदादिभ्यः संज्ञायाम् इति सूत्रेण अत्र तृण प्रत्ययः भवति। तेन शस्त्री इति शब्दः सिद्ध्यति। एवं भ्रा धातोः अत्र तृण प्रत्यये कृते सति अत्र तृण प्रत्यये कृते सति भ्रातृ इति शब्दः निष्पद्यते। एवं रूपेण अत्र उभयोः शब्दयोः साधुत्वम् अत्र कैयटेन साधितम्। अग्रे तावत् तत्र वार्तिकं वर्तते रूप्यमयटौ।
अर्थात छ प्रत्ययम परत्वात् प्रबाद्य रूप्य प्रत्ययः मयट प्रत्यय एतौ भवतः। अतएव अत्र भाष्यकारः अपि तथैव प्रतिपादयति यत् रूप्यमयटौ छात् भवति विप्रतिषेधेन। अत्र रूप्यमयटौ छात् भवति विप्रतिषेधेन रूप्यमयटोः अवकाशः देवरूप्यं देवमयं छससयो वायुदत्तात् उभयं प्राप्तं वायुदत्तरूप्यं वायुदत्तमयम्। अत्र रूप्यमयटौ छात् भवति विप्रतिषेधेन इति भाष्यपङ्क्तिः वर्तते। अत्र रूपमयटौ छात् भवतः विप्रतिषेधेन इति वाक्यं तत्र कथनीयं स्यात्। तत्र रूपमयटौ छात् भवति विप्रतिषेधेन। अत्र भवति इति कथनं वर्तते इति तावत् विचारणीयः अत्र विषयः वर्तते। रूपमयटौ भवतः इति वाक्यं स्यात्। रूपमयटौ भवति इति लिखितं वर्तते। तो रूपमयटौ छात् भवति विप्रतिषेधेन। अत्र कर्तृत्वं रूपमयटौ इत्यनयोः। अतः अत्र भवतः इति कथनीयं स्यात्। अत्र छात् भवति विप्रतिषेधेन इत्यस्य किं तात्पर्यम्? अत्र एतस्य तात्पर्यं किमपि भिन्नम् आयाति। अत्र भाष्यपङ्क्तेः तत्र भाष्यस्याशयः रूपमयटौ तत्र छ प्रत्ययं प्रबाद्य अत्र अनयोः विधानं भवति। भवति नाम विधानं भवति। रूपमयटौ छात् विप्रतिषेधेन भवतः तयोः विधानं भवति। एवं आशयम् आदाय एतत् भाष्य वाक्यम् अत्र प्रवृत्तं रूपमयटौ छात् भवति विप्रतिषेधेन। तेन अत्र दोषः न जायते, अन्यथा तु दोषास्त्येव। रूप्यमयटोः अवकाशः देवदत्तरूप्यं देवदत्तमयम् इति। रूप्यमयटोः अवकाशः वर्तते छ प्रत्ययस्य शालीयात् मालीयः इत्येव तत्र उदाहरणम्। अत्र वायुदत्तशब्दात् उभयोः प्राप्तिर्भवति। वायुदत्तशब्दः यतोहि अत्र वृद्धः वर्तते अतः वृद्धाच्छ इत्यस्य प्राप्तिः वर्तते। वायुदत्तस्य अत्र विकार इति विषये अत्र रूप्यप्रत्ययः अपि वर्तते। देवदत्तस्य तत्र वायुदत्तस्य विकारः या वायुदत्तस्य इदम् इत्यादि रूपेण अत्र रूप्यप्रत्ययः मेढ् प्रत्ययः अपि भवतेन वायुदत्तरूप्यं वायुदत्तमयम् इति भवति। अग्रे तावत् अत्र सूत्रं वर्तते। अत्र रूप प्रत्ययस्य विधायकं सूत्रं वर्तते हेतु मनुष्योभ्योऽन्यतरस्यां रूप्यः। अत्र आगत इति अर्थे तेन वायुदत्तात् आगतम् इति वायुदत्तरूप्यं वायुदत्तमयम्। तत्र सूत्रद्वयं भवति। एकं सूत्रं वर्तते रूप्यप्रत्ययविधायकं हेतु मनुष्योभ्योऽन्यतरस्याम् इति सूत्रम्। मयड् विधायकं च मयड् च सूत्रं। मयड् च सूत्रम् अपि तस्मिन्नेव अर्थे मयड् प्रत्ययस्य विधानं विदधाति इति एव रूपेण अत्र विचारः भवति। इत्थम् अत्र उभयोः सूत्रयोः अत्र विचारः अत्र समागतः। अग्रे तावत् सूत्रं वर्तते अचित्ताठक्। अचित्ताठक् छात् भवति विप्रतिषेधेन। अत्रापि एतस्य विषये विचारः अत्र करणीयः भवति यत् अचित्त विषये कथम् अत्र प्राप्तिर्भवति।
एतद् विषये अत्र उक्तमस्ति यत् तथा अचित्तादेश कालात् ठक् इति सूत्रं वर्तते। अचित्तात् आदेश कालात्, तो आदेश कालात् अचित्तवाचकात् शब्दात् अत्र ठक् प्रत्ययः भवति। तो अयं ठक् प्रत्ययः छ प्रत्ययं तत्र परत्वात् प्रबाध्य प्रवर्तते। अत्रापि प्रतिषेधस्य विषये उदाहरणमत्र दत्तं वर्तते। अचित्तात् ठक् छात् भवति प्रतिषेधेन ठकः अवकाशः आपूपिकः शाष्कुलिकः मौद्गिकः मौदकिकः, अर्थात अत्र एतस्य विग्रह क्रियते यतो हि एतस्मात् सूत्रात् पूर्वं सोस् तत्र सूत्रं वर्तते भक्ति इति सूत्रम्। सोस्य निवासः इत्यस्मात् सः अस्य इत्यर्थस्य अत्र अनुवृत्तिर्भवति। तेन एतत् सूत्रस्य अर्थः भवति अचित्तात् आदेशकालात् प्रातिपदिकात् सः भक्तिः अस्य इति विग्रहे ठक् प्रत्ययस्य विधानं भवति। अत्र अपूपा भक्तिः अस्य इति विग्रहे ठक् प्रत्यये कृते सति अपूपिका एवं शाष्कुलिः भक्तिः अस्य इति शाष्कुलिका, मोदकं भक्तिः अस्य इति मौदकिका, एते शब्दाः एवं रूपेण अत्र ठक् प्रत्यये कृते साधिताः सन्ति। छ प्रत्ययस्य अवकाशः तत्र तद्शालीयः मालीयः इत्येव पूर्वोक्तमेव वर्तते। अत्र पायस शब्दात् उभयोः प्राप्तिः वर्तते। तत्र पायस इति शब्दात् उभयोः प्राप्तिः वर्तते। पायसः भक्तिः अस्य इति विग्रहे अत्र छ प्रत्ययस्य प्राप्तिः वर्तते, ठक् प्रत्ययस्य प्राप्तिः भवति। तर्हि कस्य विधानम् अत्र भवति? तो अत्र तु ठक् प्रत्ययः अत्र छ प्रत्ययं प्रबाध्य प्रवर्तते, तेन पायसिकः इत्यरूपं सिद्ध्यति। पायसः भक्ति अस्य सिद्धि पायसिकः। अग्रे तावत् तत्र वार्तिकं वर्तते गोत्र क्षत्रियाख्येभ्यो बहुलं भूयि। तो गोत्र क्षत्रियाख्येभ्यो बहुलं भूयि इति सूत्रमेव वर्तते। अर्थात अनेन सूत्रेण विहितः यः भूय प्रत्ययः सोऽपि छ प्रत्ययं परत्वात् प्रबाध्य प्रवर्तते इति कथनस्य आशयः वार्तिककारस्य। अत्रापि वार्तिककारः यादृशम् उक्तवान् तस्य व्याख्यानम् अपि भाष्यकारः विदधाति। अत्र गोत्र क्षत्रियेभ्यो बहुलं भूयि इति यत् सूत्रं वर्तते गोत्राख्यात् क्षत्रियाख्यात् प्रातिपदिकात् बहुलतया भूय प्रत्ययस्य विधानं भवति छ प्रत्ययं परत्वात् प्रबाध्य छात् भवति विप्रतिषेधे भाष्यकारस्य पंक्तिः वर्तते। भूयः अवकाशः ग्लौचुकायनकः त्रैगर्तकः। तो ग्लौचुकायन इति शब्दः, त्रिगर्त इति शब्दः। तस्मात् तत्र अनेन सूत्रेण तत्र भूय प्रत्ययः क्रियते, तेन ग्लौचुकायनकः त्रैगर्तकः इति रूपं सिद्ध्यति। छ प्रत्ययस्य अवकाशः स्थलं तत्र शालीयः मालीयः इत्यस्तेव। अत्र मार्ग शब्दात् वत्स शब्दात् मालव शब्दात् गार्ग शब्दात् गर्ग शब्दात् क्षमतां गर्ग शब्दात् अथवा अत्र गार्गे इति शब्दः कृतः वर्तते। अतएव अत्र काशिकाकारः नारायण क्षमताम् अत्र प्रदीपकारः गार्गे इति शब्दः गृहीतः। गार्ग्यः भक्तिः अस्य। अत्र अनेन अत्र भूमि प्रत्यापस्थितिना गार्घटकस्य यकारस्य लोपः भवति। तेन गार्गः इति रूपं सिद्ध्यति। गार्गकाः इति गार्गाः एवमेव तत्र वत्स्य इति वात्स्य इति शब्दः वर्तते। वत्सस्य गोत्रापत्यं वात्स्यं वात्स्यः गर्गादिभ्यो ज्ञाय गार्ग्यः वात्स्यः
एतौ मालव शब्दः अत्र वर्तते। तत्र मालव शब्दात् वृद्धेत् कौशल इत्यादि शब्दात् ह्यङ् इति प्रत्ययः वर्तते। तेन अत्र एवं भूतः अत्र गोत्र प्रत्ययान्तः यः गर्ग शब्दः, वत्स शब्दः, मालवक शब्दः, मालव शब्दः। तो गर्गस्य गोत्रापत्यं गार्ग्यः, वत्सस्य गोत्रापत्यं वात्स्यः। अत्र गोत्र प्रत्ययान्तः गार्ग्य शब्दः, वात्स्य शब्दः। तो गार्ग्यः भक्तिः अस्य, वात्स्यः भक्तिः अस्य। एवं मालव शब्दात् तत्रापि वृद्धेत् कौशल इति सूत्रेण अत्र शङ् मालव्यो इति शब्दः वर्तते। तो मालव्यः भक्तिः अस्य इति विग्रह तस्य अपि वर्तते। अत्र उभयोः प्राप्तिः वर्तते। वृद्धाच्छ इति छ इत्यस्य प्राप्तिः, अथ च गोत्रक्षत्रियाख्येभ्यो बहुलं भूयि इति सूत्रेण भूयि प्रत्ययस्य प्राप्तिः भवति। अत्रापि परत्वात् भूयि प्रत्ययः छ प्रत्ययं प्रबाध्य प्रवर्ततेन गार्गकः, वात्सकः, मालवकः। अत्र गार्ग्य इति शब्दः, वात्स्य इति शब्दः, मालव्य इति शब्दः सर्वत्र भूयि प्रत्ययः अपस्ततेनाति सूत्रेण यकारस्य लोपः। अत्र वृद्ध्यादिकार्ये कृते सति गार्गकः, वात्सकः, मालवकः एतानि रूपाणि सिद्ध्यन्ति इत्थमत्र विचारः भवति। अग्रे तावत् वार्तिकं वर्तते णिनिरन्ते वासि ब्राह्मणेभ्यः। णिनिः अन्ते वासि ब्राह्मणेभ्यः छात् भवति विप्रतिषेधे। अत्र णिनि प्रत्ययः, णिनि प्रत्ययस्य विधानम् अत्र केन सूत्रेण भवति इत्यादि पूर्वं विचारणीयं जायते। पूर्वं णिनि सूत्र विधायकं सूत्रं किम् अत्र येन णिनि प्रत्ययः भवति। तो अत्र सूत्रं वर्तते काश्यप कौशिभ्यां ऋषिभ्यां णिनिः इति सूत्रं वर्तते। काश्यप कौशिकाभ्यां ऋषिभ्यां णिनिः। अग्रे तावत् वर्तते कलापि वैशायनान्तवासिभ्यश्च। अग्रे पुनः अग्रे तावत् तत्र वर्तते पुराणप्रोक्तेषु ब्राह्मणकल्पेषु पुनः शौनकादिभ्यश्छन्दसि। एतानि सूत्राणि णिनि विधायकानि सन्ति। किन्तु अत्र कस्य ग्रहणं भवति, कस्य विषये? तत्र केवलम् अन्तेवासि इत्यस्य और ब्राह्मण इति विषये। अन्तेवासि ब्राह्मणेभ्यः णिनिः यः भवति स छ प्रत्ययं प्रति प्रवाद्य प्रवर्तते। यदा णिनिः अन्तेवासि ब्राह्मणेभ्यः छात् भवति विप्रतिषेधः इति भाष्यपङ्क्तिः। णिनेः अवकाशः अत्र हरिद्रु इति शब्दः वर्तते। हरिद्रु इति शब्दः यः वर्तते तत्र कलाय वैशम्पायनान्ते वासिभ्यश्च इति सूत्रेण अत्र हरिद्रोः अन्तेवासी अत्र एवं विग्रह वर्तते। तो हरिद्रोणा प्रोक्तम अधीयते, हरिद्रोणा प्रोक्तम अधीयते, तेन प्रोक्तम अधिकारः वर्तते। तो हरिद्रोणा प्रोक्तम अधीयते इति हरिद्रविणः इति प्रयोगः अत्र वर्तते। तो हरिद्रविणः इत्यत्र अत्र कलापि वैशम्पायनान्ते वासिभ्यश्च इति सूत्रेण णिनि प्रत्ययः भवति, णिनि प्रत्ययः प्राप्तः, णिनि प्रत्ययः भवति। अथ च अत्र छ प्रत्ययस्य प्राप्तिः वर्तते। किन्तु अत्र णिनि प्रत्ययः किं करोति? णिनिरन्ते हरिद्रविणे इति णिनि प्रत्ययस्य छस्य अवकाशः अत्र वर्तते। तावत् शालीयः मालीयः अत्र अरुण शब्दः एवं शाट्यायन शब्दः अत्र वर्तते। अरुण शब्दः शाट्यायन शब्दः। अरुण इति शब्दे अरुण इति शब्दः नास्ति। अरुणस्य अपत्यं पुमान् आरुणिः इति शब्दः वर्तते। तो एवं रूपेण अत्र एवं षटस्य अपत्यं शाट्यः। तत्र शाट्य इति शब्दात् आरुण इति शब्दात् अत्र छ प्रत्ययस्य प्राप्तिः वर्तते। तेन प्रोक्तम् इत्यर्थे। अथ च अनेन सूत्रेण णिनेः अपि प्राप्तिः वर्तते।
तत्र णिनि प्रत्ययः परत्वात् छ प्रत्ययं प्रबाध्य प्रवर्तते तेन आरूढिनः शाट्यायिनः एतेषां प्रयोगाणां सिद्धिः भवति। अत्र शाट्यायिन इति विषये ज्ञातव्यं वर्तते। शटस्य अपत्यं शाट्यः, शाट्यस्य अपत्यं युवा इति विग्रहे ययोस् इति सूत्रेण अत्र फक् प्रत्ययः भवति। शाट्यायनेन प्रोक्तं ब्राह्मणम् अधीयते इत्यर्थ विवक्षायाम् अत्र यूनि लुग् भवति। तेन फक् योऽन्यत्र स इति पक्षे लुग् अभावः, पक्षे अत्र लुग् न भवति। अत्र पुराण प्रोक्तेषु इति सूत्रेण अत्र णिनि प्रत्ययः कयिटः कथि आरूढिनः शाट्यायनः इत्यर्थ। पुराण प्रोक्तेषु ब्राह्मणकल्पेषु अत्र शाट्यायनिनः इति प्रयोगः सिद्धान्तकौमुद्यामपि आयातः वर्तते। तो एवं रूपेण एतस्य वार्तिकस्य व्याख्यानं भगवता पाणिनिना तत्र पतञ्जलिना कृतं वर्तते। अग्रे तावद् वार्तिकं वर्तते पत्रपूर्वाध्याय। अत्र उच्यते पत्रपूर्वादय इति सूत्रेण विहितः यः अय प्रत्ययः सः छ प्रत्ययं परत्वात् प्रबाध्य प्रवर्तते। यथा पूर्वम् उक्तम् आसीत् परत्वं यत्र भवति तत् सर्वत्र विप्रतिषेधे परं कार्यम् इति रीत्या विप्रतिषेधार्थात् तुल्यबलविरोधः स्वीक्रियते। अतः तुल्यबलविरोधविषये अपि तत्र चिन्तनीयं भवति यत् अत्र छ प्रत्ययस्य अवकाशः कुत्र, एवमेव पत्रपूर्वादय इति सूत्रस्य अवकाशः कुत्र, पुनः उभयोः कुत्र प्राप्तिः इति सर्वं विचार्य अत्र भाष्यकारः कथयति अयः अवकाशः औष्ट्रम् औष्ट्ररथम्। अत्र पत्रपूर्वादय इति सूत्रे पत्र शब्दः वाहनवाची भवति। पत्रं वाहनम्। अत्र पत्रं वाहनम्, तो पत्रपूर्वात् अर्थात वाहन पूर्वात्। तो अत्र पत्र शब्दादपि भवति, तत्र पत्रपूर्वात् शब्दादपि भवति। तेन अत्र अश्वरथस्य इदम् आश्वरथं तत्तस्येदम् इति सूत्रस्य अधिकारे एतत् सूत्रं वर्तते। इतः पूर्वं तत्र तस्येदम् इति सूत्रं वर्तते। अतः अत्र यः प्रयोगः अत्र भाष्ये दत्तः वर्तते औष्ट्रम् औष्ट्ररथम्। अत्र उष्ट्रस्य इदम् औष्ट्रम्, अत्र अण् प्रत्ययः अय प्रत्ययः। एवमेव उष्ट्ररथस्य इदम् औष्ट्ररथम्, अर्थात पत्र वाहनवाचकः शब्दादपि भवति। वाहनवाचक शब्दः यस्मात् पूर्वं भवति अयं भूतं यत् प्रातिपदिकं तस्मादपि भवति। अतएव अत्र भाष्यकारः औष्ट्रम् औष्ट्ररथम् इति प्रयोगद्वयम् अत्र उदाहृतं भाष्यकारेण। छ प्रत्ययस्य अवकाशः शालीयः मालीयः स एव यः सर्वत्र तथा समागतः। अत्र वाम शब्दः इति वर्तते। वामी इति शब्दः, वामी इति शब्दः, वामी इति शब्दः यः वर्तते, वामी इत्यस्य अर्थः भवति वडवा इति। वामी वडवा, तत्र बाह्य भवति तत्। तो एवं वाम्या इदं, वाम्याः इदम् इति विग्रहे अत्र छ प्रत्ययस्य प्राप्ति वर्तते। वृद्धाच्छ इति सूत्रेण, पत्रपूर्वादय इति सूत्रेण अय इत्यस्य प्राप्तिर्भवति। तो अत्र अय प्रत्ययः छ प्रत्ययं प्रबाध्य प्रवर्तते इति भाष्यकारस्य वार्तिककारस्य आशयः। अग्रे तावत् वार्तिकं वर्तते द्वन्द्वाद् गुण वैर मैथुनिकयोः। अत्र एकं सूत्रं वर्तते द्वन्द्व गुण वैर मैथुनिकयोः। तो द्वन्द्वाद् गुण वैर मैथुनिकयोः इत्यस्य तात्पर्यं भवति यत् यत्र
वैरः भवति। एवं भूतः द्वन्द्व समास समस्तः शब्दः वर्तते। तत्र विषये अयं प्रयोगः वर्तते। यतो हि तत्र प्रयोगः सिद्धान्तकौमुद्यां काको लूकिका कुत्स कुशिका इत्येवं रूपेण अत्र दत्तं वर्तते। तो काकश्च तत्र उल्लूकिकश्च अनयोः इति काकोल्लूकिके इति भवति। अत्र काकोल्लूकिकाभ्यां या क्षम्यतां काकोल्लूकिकयोः इयम् इति विग्रहे अत्र अय् प्रत्ययः भवति। तेन स्त्रीत्वविवक्षां काकोल्लूकिका इति रूपं सिद्ध्यति। अत्र छ प्रत्ययस्य प्राप्तिः वर्तते, अय् प्रत्ययस्य प्राप्तिः वर्तते। अत्र नैन क्षम्यताम्, अत्र वुन प्रत्ययस्य प्राप्तिः वर्तते, अत्र च छ प्रत्ययस्य प्राप्तिः वर्तते। अत्र वुन प्रत्ययः भवति, तेन काको लूकिका इति रूपं सिद्ध्यति। एतस्य तात्पर्यम् अतएव अत्र उक्तमपि वर्तते भाष्ये ग्रन्थेऽपि द्वन्द्वाद् वुनवैर्मथुनकयोः छाद् भवति विप्रतिषेधेन पुनः अवकाशः अहिनकुलिकः अहिनकुल अहिश्च नकुलश्च इति अहिनकुलौ तयोः इयम् अहो नकुलिका। तत्र टाप् प्रत्ययः एवं च अत्र इत्ते कृते सति अहिनकुलिका इति रूपं भवति। एवं छस्य अवकाशः शालीयः मालीयः। अत्र काको लूक इति शब्दे श्ववराः इति शब्दे छस्यापि प्राप्तिः वर्तते, अथ छ प्रत्ययस्य प्राप्तिः वर्तते, अथ च वुन प्रत्ययस्य प्राप्तिः वर्तते। वुन प्रत्ययः अत्र परत्वात् प्रवर्ततेन स्त्रीत्वविवक्षायां काको लूकिका श्वावराहिक इति रूपं सिद्ध्यति। अत्र श्व इत्यत्र शुनो दन्तदंष्ट्रा इति सूत्रेण अत्र श्व इत्यत्र दीर्घः वर्तते। अत्र च श्वा च वराहश्च इत्यत्र दन्तात् येषां च विरोधः शाश्वतिकः इति सूत्रेण अत्र एकवत् भावः भवति। एवं रूपेण अनयोः सिद्धिः अत्र दर्शिता भगवता भाष्यकारेण। अग्रे तावत् वार्तिकं वर्तते गोत्रचरणाद् भूयि। गोत्रचरणाद् भूयि इति यत् सूत्रं वर्तते, तस्मात् गोत्रवाचकात् चरणवाचकात् शब्दात् तत्र भूयि प्रत्ययस्य विधानं भवति। एतद् अयं भूयि प्रत्ययः छ प्रत्ययं परत्वात् प्रबाध्य प्रवर्तते। अत्रापि प्रतिषेधस्य स्वरूपं दर्शयति भगवान् भाष्यकारः। भूयः अवकाशः ग्लौचुकायनकं म्लौचुकायनकं काठकं कलापकम् एवं अत्र भूयि प्रत्ययस्य उदाहरणानि अत्र दत्तानि सन्ति। छ प्रत्ययस्य उदाहरणं तत्र शालीयः मालीयः एवं अत्र गार्गकं वात्सकं मौदककं पैपलादकम् एते चत्वारः प्रयोगास्त्र दत्ताः भवन्ति। गर्गस्य गोत्रापत्यं गार्ग्यः, वत्सस्य गोत्रापत्यं वात्स्यः, एवं तत्र मुदकस्य अत्र मोदक शब्दानात् मुदकस्य अत्र एवं तत्र मोद इति शब्दः, मौद पैपलाद इति शब्दद्वयं वर्तते। अत्र मौद शाखां यः अध्येति, यः पैपलाद शाखां अध्येति, तत्र मौद शाखाध्यायः वर्तते। अत्र तेन मौद इति चरणं न शाखा इति रूपं, चरण इति शाखा शब्दः अत्र। अतः अत्र मौद शाखाम् अधीते, पैपलाद शाखाम् अधीते, तो अत्र चरणवाचकः मौद शब्दः पैपलाद शब्दः। अत्र उभयोः अर्थात् अत्र छ प्रत्ययस्य प्राप्तिः वर्तते। अथ च गोत्रचरणाद् भूयि इति सूत्रेण भूयि प्रत्ययस्यापि प्राप्तिः वर्तते। तत्र परत्वात् अत्र भूय प्रत्ययः छ प्रत्ययं प्रबाध्य प्रवर्तते। तेन मौदकं मौदमिति शाखां
अधीते इति अधीते तत्र मौदकम या मौदस्य इदं चरणम मौदकम पैप्पलादस्य इदं चरणम पैप्पलादकम इत्यभ्योति भवितुम् अर्हति। एवं रूपेण अत्र इदम् इत्यर्थे अनेन सूत्रेण तथा कार्यं कर्तुं शक्यते। यतोहि अत्र यद् विधानं वर्तते तस्येदम् इत्यधिकारे एव अत्र द्वन्द्वात् बुन् वैर्मध्यक इति सूत्रं वर्तते। इदमर्थे एव एतेषां प्रसिद्धः। अतः गार्ग्यस्य इदं गार्गकं वात्स्यस्य इदं वात्सकम् एवं मौदस्य इदं मौदकम् एवं पैप्पलादस्य इदं पैप्पलादकम् एवं रूपेण अत्र छ प्रत्ययं प्रबाद्य अत्र भूमि प्रत्यय कृते सति एतानि उदाहरणानि सिद्ध्यन्ते। अग्रे तावद् वार्तिकं वर्तते कण्वादियोण विधेः। तो कण्वादिभ्यो अण् भवति इयोण भवति। अत्र एवं रूपेण अत्र विचारः अत्र समागतः। तो अत्र कण्वादिभ्यः यः अण् एवं अत्र इयोण भवति इति यत् सूत्रम्, तो अत्र एताभ्यां सूत्राभ्याम् अत्र यत् कार्यं जायते इत्यस्मात् यः तत्र भूय प्रत्ययः भवति विप्रतिषेधेन, अर्थात अण् प्रत्ययं प्रबाद्य अत्र प्रवर्तते भूय प्रत्ययः। कण्वादिभ्यो अण् भवति एवं इयन्तात् अण् भवति इत्यस्य अवकाशः अत्र काण्वाः दण्डमाणवाः दाक्षाः दण्डमाणवाः एवं रूपेण अत्र एतेषां प्रवर्तते। भूय इत्यस्य तत्र प्राधान्यं वर्तते। भूय प्रत्ययस्य उदाहरणान् यत् पूर्वं समागतं ग्लौचुकायनकं म्लौचुकायनकं काठकं कालापकम् एतानि उदाहरणानि यत्र दत्तानि सन्ति। अत्र कण्व शब्दात् दक्ष शब्दात् उभयोः अपि प्राप्तिः वर्तते। अत्र कण्व शब्दः अत्र गर्गादिगणे पठितः वर्तते। अतः अत्र कण्व तत्र गर्गादिभ्यो य इति सूत्रेण कण्व शब्दात् य प्रत्यय कृते काण्व्य इति शब्दः वर्तते। तो काण्व्यस्य इदम् इति विग्रहे अत्र भूय प्रत्ययस्य प्राप्तिः वर्तते, अण् प्रत्ययस्य प्राप्तिः वर्तते। तत्र अण् प्रत्ययं प्रबाद्य अत्र भूय प्रत्ययः भवति, तेन काण्वकम्। अतएव अत्र उक्तं वर्तते यत् कण्वादिभ्यो अण् भवति यो अण् भवति एतस्मात् भूय भवति प्रतिषेधः, अर्थात् भूय प्रत्ययस्यैव तत्र परत्वात् विधानं भवति। अतः भूय प्रत्ययस्य विधाने सति काण्वकं दाक्षम्। एवमेव दक्षस्य अपत्यं दाक्षी इति भवति। अत्र इयन्तः दाक्षशब्दः, तत्र इयन्तः तत्र अण् प्रत्ययः प्राप्तः वर्तते इयः अण् इत्यनेन। एवं अत्र तत्र भूय प्रत्ययस्य प्राप्तिः वर्तते। भूय प्रत्ययः अत्र भवति तेन इयन्तात् न तु अण् प्रत्ययः, तेन दाक्षकम् इति रूपं सिद्ध्यति। अग्रे तावत् वार्तिकं भवति ठय इठाभ्याम् और देशे ठय इति वर्तते वार्तिकम्। अर्थात ठय प्रत्ययम् इठ इति प्रत्ययम् परत्वात् प्रबाध्य और देशे ठय इति सूत्रेण ठय प्रत्ययस्य विधानं भवति। तो पूर्वं ठय इठ प्रत्ययोः विधानस्य चर्चा समागता। यत्र ठय प्रत्ययस्य इठ इति प्रत्ययस्य उभयोः विधानस्य पूर्वं तत्र विचारः सञ्जातः। तो तत्रैव ठय इठ इति प्रत्यययोः यः विचारः सञ्जातः, तस्मात् सूत्रात् तत्र विहितयोः ठय इठ प्रत्यययोः अत्र बाधनं विधाय
अनेन ओर देशे ठय इति सूत्रेण ठय प्रत्ययस्य विधानं भवति। अत्र ठय इठ योः अवकाशः भवति। तत्र कारतन्त विकी कारतन्त विका अर्थात ठय प्रत्ययस्य विधानं यदा भवति तदा स्त्रीत्व विवक्षायां गीति सति टिड्ढाण इति सूत्रेण तदा अत्र ङीप् प्रत्यय कृषि तत्र कारतन्त विकी इति रूपं सिद्ध्यति। किन्तु यदा इठ प्रत्ययस्य विधानं भवति तदा स्त्रीत्व विवक्षां टापि सति कारतन्ति विका इति रूपं जायते इति अनयोः भेदः। ठय प्रत्ययान्तः तत्र स्त्रीत्व विवक्षायां ङीप् प्रत्ययं लभते, इठ प्रत्ययान्तः स्त्रीत्व विवक्षायां टाप् प्रत्ययं लभते इति अयम् उभयोः तत्र भेदः वर्तते। तो ओर्देशे ठय भवति इत्यस्य अवकाशः निषादकर्षुः इति शब्दः तस्य नैषादकर्षुकः अतिश्रुतान्तात् क इति सूत्रेण ठ इत्यस्थाने क आदेशे सति आदिवृत्तौ सत्यां नैषादकर्षुकः इति रूपं भवति। अत्र नापित वास्तु इति शब्दः तस्मात् उभयोः प्राप्तिर्भवति। अर्थात् अत्र ठय इठ प्रत्ययस्य प्राप्तिः वर्तते, ठय प्रत्ययस्य प्राप्तिः वर्तते। तो ओर्देशे ठय इति सूत्रेण अत्र ठय प्रत्ययस्य विधानं भवति। तेन नापित वास्तुकः इति रूपं सिद्ध्यति। तो एवं एतस्य विषये विचारः वर्तते। अग्रे तावत् पुनः वार्तिकमस्ति नवाठयो अनवकाशत्वात्। नवा अर्थः विप्रतिषेधः अर्थात् तत्र विप्रतिषेधस्य आवश्यकता नास्ति। किं कारणं? ठयः अनवकाशत्वात्। ओर्देशे ठय इति सूत्रं यत् वर्तते तस्सः अनवकाशः वर्तते। अनवकाशात् ठय इठौ बाधिष्यते। अनवकाशः नाम अपवादः। यतोहि तत्र निरवकाशो विधिरपवादः भवति इति कृत्वा अत्र अनवकाशात् ठय इठौ बाधिष्यते इत्यस्य तात्पर्यं भवति अत्र ठय इठौ अपवादत्वात् अत्र प्रबाधते ठय प्रत्ययः इति एतस्य आशयः। ननु केच इदानीम् अवकाशः प्रयुक्तः यद् वृद्धम् अनुवर्णान्तं वाहिकग्रामः स ठय इठयोः अवकाशः। तात्पर्यं किं वर्तते? ठय इठ इति प्रत्ययस्य अवकाशस्थलं भवति यः अनुकारान्तः अर्थात् उकारान्तः शब्दः नास्ति सः भवति तस्य अवकाशः। यथा वाहिग्रामः स इठयोः अवकाशः भवति। यद् अवृद्धम् उवर्णान्तम् अवाहिकग्रामः सः ठयः अवकाशः भवति। यद् अवृद्धम् अर्थात् वृद्धं नास्ति, उवर्णान्तम् अपि वर्तते, वाहिकग्रामदेशवाची सापि नास्ति, सः ठयः अवकाशः भवति। किन्तु यद् वृद्धम् अपि वर्तते, वर्णान्तम् अपि वर्तते, वाहिकग्रामो अपि वर्तते, तस्मात् तत्र उभयोः प्राप्तिर्भवति। अर्थात् ठय इठ इत्यनयोः अपि प्राप्तिर्भवति और देशे ठय इति सूत्रस्य प्राप्तिर्भवति। तो एवं रूपेण अत्र प्रतिषेधः आयाति। फलतः परत्वात् ठय इति कथं न कथनीयम्, अनवकाशत्वात् ठय इति कथं कथनीयम् इति विषये जिज्ञासा वर्तते। तो अत्र उच्यते भाष्यकारः एवं तर्हि न अयम् अस्य विप्रतिषेधस्य उपालम्बः। अयं विचारः यः वर्तते सः अस्य विप्रतिषेधस्य उपालम्बः न, अस्य विप्रतिषेधस्य उपालम्बः नास्ति। तो कस्य तर्हि वर्तते? उच्यते छादोर्देशे कालाठ्ठय इत्येतस्य। छात और देश अर्थात जहाँ यत्र छ प्रत्ययः वर्तते और देशे ठय इति सूत्रात् ठय प्रत्ययस्य प्राप्तिः वर्तते, या और देश विषये अत्र कालाठ्ठय इति सूत्रेण तत्र ठय प्रत्ययस्य प्राप्तिः वर्तते, तस्मिन् विषये विप्रतिषेधः भवति इत्यस्य आशयः। पुनः प्रश्नः भवति ननु च तत्रापि अवकाशः प्रक्लिप्तः। कथं तत्र अवकाशः प्रक्लिप्तः? उच्यते यद् अवृद्धम् अनउवर्णान्तं सच्छस्य अवकाशः। यद् वृद्धं वर्तते किन्तु उवर्णान्तं नास्ति,
सः अवकाशः छ प्रत्ययस्य भवति। यद् अवृद्धम् उवर्णान्तं स ठयः अवकाशः, यद् वृद्धम् अभ्यर्थे वर्णान्तं वर्तते सः देशः, तत्र उभयोः अवकाशः भवति। तदा उच्यते तदा एवं रूपेण अत्र छ प्रत्ययं प्रबाध्य अत्र ठ प्रत्ययः भवितुमर्हेत् इति प्रश्नः पुनः तत्र स्थापितः। तस्मिन् विषये भाष्यकारः समादधाति एवं भूते विषये तत्र वृद्धात् प्राचाम् इत्यनेन वृद्धग्रहणेन किं क्रियते इति पूर्वं तत्र प्रश्नः समायाति। यत् वृद्धात् प्राचाम् इति यत् सूत्रं वर्तते, तो वृद्धात् प्राचाम् इति यत् सूत्रं, तत् सूत्रं हि तत्र प्राग्देशवाचिनः वृद्धाद् एव इति नियमार्थं करोति। तेन प्राग्देशवाची यः वृद्धः शब्दः, यथा अत्र आठकजम्बु शब्दः शाकजम्बु इति शब्दः गृहीतः वर्तते, तत्र एवं स्थले अत्र ठञ् प्रत्ययः भवति, एवं रूपेण अत्र उक्तम् अस्ति। यावत् ब्रूय अत्र अतएव वृद्धात् प्राचाम् इत्यनेन वृद्धग्रहणेन किं क्रियते इति प्रश्नः। तत्र समादधाति भाष्यकारः यावत् ब्रूयात् पूर्वस्मिन् योगे वृद्धाच्च अवृद्धाच्च, अर्थात् पूर्वस्मिन् योगे नाम तो और देशे ठञ् इति सूत्र विषये सः शब्दः वर्णान्तः तत्र वृद्धा भवेत् वा अवृद्धो वा भवेत्, उभयोः तत्र ग्रहणं भवति, केवलं वृद्धस्य ग्रहणं न भवति। तो यद् एतस्मिन् योगे वृद्धग्रहणं तद् अनवकाशं, तो अत्र अर्थात यत् सूत्रं वर्तते अत्र वृद्धात् प्राचाम् इति सूत्रं, तत्र यत् वृद्धग्रहणं वर्तते तो अद् तस्मिन् तत्र और देशे ठञ् इति सूत्र विषये यद् वृद्धग्रहणम् यत् अत्र एतस्य उभयत्र प्राप्तिः वर्तते वृद्धे अवृद्धे वा, किन्तु वृद्धात् प्राचाम् इत्यत्र यद् वृद्धिग्रहणं तद् अनवकाशं वर्तते, अर्थात् तस्य प्राप्तिः नास्ति। तो तस्य अनवकाशत्वात् अत्र अनवकाशत्वात् अत्र अबाधत्वादेव प्रवृत्तिः भविष्यति, अत्र विप्रतिषेधस्य आवश्यकता नास्ति। अतः अयुक्तः विप्रतिषेधः, अत्र यः विप्रतिषेधः स अयुक्तः नाम युक्तिसङ्गतः नास्ति, अपवादत्वेनैव कार्यस्य सत्त्वात्। यतो हि अपवादः सर्वतो बलीयान् भवति, तन्नित्यन्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः, तेन अपवादः सर्वथा बलीयान् भवति। अतः विप्रतिषेधः एव तत्र नास्ति, विप्रतिषेधस्य अभावात् अबाधत्वात् अत्र ठञ् प्रत्ययः भवति इत्येव तत्र कथनीयमस्ति। एवं रूपेण एतस्य व्याख्यानं जातम्। अग्रे तावत् वार्तिकं भवति योपध प्रस्थादीनां भूयि इति वार्तिकम्। इति वार्तिकं किं प्रतिपादयति? योपध प्रस्थादीनां भूय ठञ् इठाभ्यां भवति प्रतिषेधे। अत्र एवम् अस्ति, योपध प्रस्थादीनाम् अत्र सूत्रं वर्तते पूर्वबाहान्ताच्च इति सूत्रं वर्तते। एवम् अत्र रोपधेतोः प्राचाम् इत्यपि सूत्रं वर्तते। एवं भूतानि यानि सूत्राणि तानि यत् कार्यं कुर्वन्ति तत्र अत्र पूर्वं तत्र योपध विषये धन्ययोपधात् गुञ् इति सूत्रं वर्तते। तस्मादेव गुञ् प्रत्ययस्य पृष्ठपूर्वहान्ताच्च इति सूत्रेपि अनुवर्तनं भवति। अतः योपध इत्यत्र धन्ययोपधात् गुञ् इति सूत्रस्य ग्रहणम्, अथ च प्रस्थादि इत्यनेन पृष्ठपूर्वहान्ताच्च इति सूत्रस्य ग्रहणम्। तो तेन धन्ययोपधात् गुञ् इति सूत्र विहितः यः गुञ् प्रत्ययः, अथ च पृष्ठपूर्वहान्ताच्च इति सूत्रेण विहितः यः गुञ् प्रत्ययः, सः गुञ् प्रत्ययः ठञ् इति इठ इति प्रत्ययद्वयं प्रबाध्य परत्वात् भवति इति एतस्य भाष्यस्य आशयः। अत्रापि विप्रतिषेधः प्रदर्श्यते। योपधात् ठञ् इत्यस्य अवकाशः भवति,
सांकाश्यकः कापिल्यकः। यतो हि सांकाश्य इति शब्दः कापिल्य इति शब्दः योपधः वर्तते। एवं ठञ् इठयोः तत्र उदाहरणं पूर्वं यद् दत्तं वर्तते कारतन्त विकी कारतन्त विका इति उदाहरणम् अत्र वर्तते। अत्र कारतन्त विकी इति ठञ् इत्यस्य उदाहरणं, कारतन्त विका इति इठ इति प्रत्ययस्य उदाहरणं वर्तते। तो एवं अत्र एवं अनयोः उदाहरण विषये चर्चा समागता। एवं अत्र दासरूप्यं नाम वाहिक ग्रामः, तस्मात् दासरूप्य इति शब्दात् उभयोः प्राप्तिः भवति। अर्थात् ठञ् इठ इति प्रत्यययोः अपि प्राप्तिः वर्तते, भूय इति प्रत्ययस्य प्राप्तिः वर्तते। तत्र परत्वात् भूय प्रत्ययः ठञ् इति प्रत्ययम् इठ इति प्रत्ययं प्रबाध्य प्रवर्तते, तेन दासरूप्यकः इति शब्दः प्रवर्तते। इति तु योपध विषये विप्रतिषेधः वर्तते। अधुना प्रस्थान्तात् विषये तत्र उच्यते प्रस्थान्तात् भूय इत्यस्य अवकाशः भवति मालापृस्थकः, ठञ् इठयो इत्यस्य अवकाशः पूर्वदत्तः एव अवकाशः वर्तते कारतन्त विकी कारतन्त विका इति। अत्र पातान पृष्ठ इति शब्दः वर्तते। पातान पृष्ठं नाम वाहिक ग्रामः, तस्मात् उभयं प्राप्नोति। अर्थात् ठञ् इठ इत्यनयोः प्रत्ययोः प्राप्तिः अथ च भूय प्रत्ययस्य प्राप्तिः वर्तते। अत्र प्राप्तः यः भूय प्रत्ययः स ठञ् इति प्रत्ययम् इठ इति प्रत्ययं च प्रबाध्य परत्वात् प्रवर्तते, तेन पातान पृष्ठकः इति रूपस्य सिद्धिः भवति। एवं पुरान्तात् भूय भवति इत्यस्य अवकाशः काञ्चीपुरम्। यतो हि तत्र यत् सूत्रं वर्तते प्रस्थपूर्वहान्त, तो प्रस्थान्त शब्दस्य उदाहरणं दत्तम्। अधुना पूर्व इति शब्दस्य उदाहरणं भवति, अनन्तरं वहान्त इति शब्दस्य उदाहरणं भवति। तो पूर्वान्त इत्यस्य उदाहरणमत्र काञ्चीपुरं, काञ्चीपुर इति शब्दः, तस्य भूय प्रत्ययः अवकाशः भूय प्रत्यय कृते काञ्चीपूरकः इति रूपं जायते। एवं ठञ् इठयोः अत्र पूर्वदत्तः एव प्रयोगः भवति कारन्तवि कारन्तविका इति। अत्र नान्दीपुर इति शब्दः व्यावाहिक ग्रामे प्रसिद्धः वर्तते, तस्मात् उभयोः प्राप्तिः भवति। अर्थात् ठञ् इठ इति प्रत्यययोः अपि प्राप्तिः वर्तते, भूय इति प्रत्ययस्य प्राप्तिः वर्तते। भूय इति प्रत्ययः ठञ् इठौ प्रबाध्य प्रवर्तते, नान्दीपूरकः इति रूपं जायते। एवं वहान्तात् भूय भवति अवकाशः वर्तते वातवाह इति शब्दः। तो वातवाहस्य इदं वातवाहकः। ठञ् इठयोः तत्र पूर्वमेव उदाहरणद्वयं कारन्तविकी कारन्तविका इति। अत्र कौकडी वह इति यः शब्दः वर्तते स वाहिग्राम विशेषः, तस्मात् उभयोः प्राप्तिः वर्तते, ठञ् इठयोः प्राप्तिः वर्तते। अथ च भूय प्रत्ययस्य प्राप्तिः वर्तते, भूय प्रत्ययः अत्र भवति तत्र ठञ् इठ प्रत्ययौ प्रबाध्य परत्वात्। एवं अनयोः विचारः जातः। अग्रे तत्र वर्तते ओश्च ठञः। ओश्च ठञः भूय भवति विप्रतिषेधः। अत्र ओश्च ठञः अर्थात ओकारान्तात् भवति। ओश्च ठञो भूय भवति, तो ओर देशे ठञ् इति सूत्रेण अत्र ठञ् प्रत्ययः भवति, भूय प्रत्ययस्य प्राप्तिर्भवति। अत्र तर्हि भूय प्रत्ययः भवति ठञ् प्रत्ययं प्रबाध्य। यथा अत्र ओकारान् ठञ् प्रत्ययस्य अवकाशः भवति नैषादकर्षुकः, निषादकर्षु इति शब्दः वर्तते। और तत्र ओर देशे ठञ् इति सूत्रेण अत्र ठञ् प्रत्ययः प्राप्तिः भवति, अर्थः प्रत्यक्षरितार्थेन नैषादकर्षुकः इति भवति। अत्र भूय प्रत्ययस्य अवकाशः अत्र वर्तते। अत्र यथा सांकस्यकः नयन क्षमताम्, अत्र भूय प्रत्ययस्य अवकाशः अत्र वर्तते। तत्र
तत्र सांकाश्यकः तत्र अवकाशः वर्तते। अत्र शब्दः भवति आप्रीतमायु इति शब्दः, अयम् उकारान्तो हि वर्तते। एवं तत्र तादृशः तत्र ओकारान्तो भी वर्तते। अथ च अत्र योपधोऽपि वर्तते, आप्रीतमायु इति शब्दः। अतः अत्र वुञ् इत्यस्य प्राप्ति वर्तते। कस्य तत्र विधानं स्यात्, ठञ् प्रत्ययस्य वा स्यात् वुञ् प्रत्ययस्य। अत्र भाष्यकारः कथयति परत्वात् अत्र वुञ् प्रत्ययः भवति, तेन आप्रीतमायवकः इति रूपं जायते वुञ् प्रत्ययः। एवं अग्रे तत्र वार्तिकं भवति जनपदानामकाणौ। जनपदानां तत्र अकाणवोष्ठयो भवति विप्रतिषेधे। यदा अत्र अक अणौ ओष्ठयो भवति, अत्र किं तात्पर्यम् एतस्य वर्तते यत् अत्र एवं वर्तते यत् एवमस्ति। तो जनपदवाची यः शब्दः वर्तते, तो जनपद तदवध्योश्च इति सूत्रेण अत्र वुञ् प्राप्तिः भवति। तो वुञ् इत्येव अक् इत्यस्य वर्तते। एवमेव अत्र अण् प्रत्ययस्य विधानं भवति। अक अण्, अणिति प्रत्ययस्य विधानं कुत्र भवति, केन सूत्रेण भवति? यत् अण् प्रत्ययस्य विषये एषा या चर्चा अत्र समागता, तत्र तस्येदमिति सूत्रं वर्तते। तस्मात् अणित्यस्यापि प्राप्तिः तेन रूपेण अत्र जायते। अण् विषयेपि एषा चर्चा अत्र समागता, यतोहि तादृशः विषयः अत्र प्रवर्तितः वर्तते। तो एवं अत्र अयं विषयः समायोज्यते। तो जनपद तद्वध्योश्च इति जनपदवाचिनः अत्र वुञ् प्रत्ययः, वुञ् इत्यस्यैव अत्र स्वरूपम् अक् इत्युक्तं वर्तते। एवं ओष्ठयो, ओष्ठयानाम् ओर्देशे ठञ् इति प्राप्तः यः ठञ् प्रत्ययः। तो अत्र जनपदवाची यः अक् प्रत्ययः अथ च यः अण् प्रत्ययः, तौ उभौ प्रत्ययौ ओर्देशे ठञ् इति ठञ् प्रत्ययं परत्वात् प्रवाद्य प्रवर्तेते इति अस्य आशयः। यथा अत्र अकस्य अवकाशः आङ्गकः इति, अङ्गशब्दः, अङ्गदेव जनपदवाची शब्दः, अङ्गदेशः अङ्गजनपदवाची शब्दः वर्तते। अतः अत्र जनपदवाचिनः अत्र अङ्गशब्दात् अत्र वुञ् प्रत्ययः भवति, तेन आङ्गकः इति रूपं सिद्ध्यति। एवं तत्र जिह्वानां जनपदः तस्मात् उभयं प्राप्नोति जैवकः। तो जिह्वा इति शब्दात् अत्र जनपदवाची वर्तते। तो ओष्ठयः स एव, ओष्ठयः अवकाशः सत नैषादकर्षुकः इति अवकाशः वर्तते। अत्र जिह्वा इति शब्दः वर्तते, सः जनपदवाची अपि वर्तते, तस्मात् उभयोः प्राप्तिः वर्तते। किन्तु अत्र ठञ् प्रत्ययं प्रवाद्य अत्र वुञ् प्रत्ययः भवति, तेन जैवक इति रूपं शब्दः। एवं अणः अवकाशः वर्तते। अत्र तत्र आर्षिकः ऋषिकशित् शब्दः, तो ऋषिक शब्दः इति अत्र भवति। अत्र कोपधा दण् इति सूत्रेण अत्र अण् प्रत्ययः भवति, ऋषिक इति शब्दः, तेन आर्षिकः इति रूपं सिद्ध्यति। एवं अत्र
ओष्ठ इत्यस्य नैषादकर्षुकः इति रूपं वर्तते। अत्र इक्ष्वाकु इति शब्दः इक्षासुदौ उवर्णान्तोऽपि वर्तते, जनपदवाचिपि वर्तते, तस्मात् उभयं प्राप्नोति। तर्हि अत्र अणप्रत्ययं प्रबाद्य अत्र ऊय प्रत्ययः भवति, तेन ऐक्ष्वाकः इति रूपं जायते। एतस्मिन् विषये अपरं वार्तिकं वर्तते, यः भाष्यकारः कथयति, वार्तिककारः नवा भूय अपवादत्वात् अणः। नवा अर्थः विप्रतिषेधः, अर्थात भूय प्रत्ययः अपवादत्वात् अणं बाधितुं नार्हति इति एतस्य तात्पर्यम्। नवा अर्थः विप्रतिषेधः। प्रश्नः भवति किं कारणं? यतो हि विप्रतिषेधः तादृशः पूर्वं प्रदर्शितः, तेन परत्वात् अणं प्रबाद्य भूय प्रवर्तते। भवान् अधुना कथयति यत् अणः अबाधत्वात् भूय बाधकः न भवति इति। उभयत्र विरुद्ध कथनस्य किं तात्पर्यं वर्तते? अतः प्रश्नः भवति किं कारणं? तत् उच्यते यत् अणः भूय तत्र अपवादः भवति, अर्थात भूय प्रत्ययः अण प्रत्ययम् अपवादत्वात् प्रबाध्य प्रवर्तते इति कथनस्य आशयः। तेन अतएव अत्र भाष्यकारः कहते भूय अपवादत्वात् अणः बाधकं भवति। भूय अपवादतः भूय अपवादः अण, भूय च ओष्ठयं बाधिष्यते। भूय तत्र भूय अपवादः अण भवति, भूय प्रत्ययश्च ओर्देशे ठञ् इति प्राप्तं ठयं प्रबाध्य प्रवर्तते। अस्मात् हेतोः अपवादः भवति, न तु विप्रतिषेधेन तस्य बाधकः भवति, अभी तु अपवादत्वात् बाधकः भवति इत्यस्य तात्पर्यम्। तो अपवादः तु परमबाधकः भवति इति कृत्वा अपवादस्य समक्षं तस्य स्वरूपं तथा न भवितुमर्हति इति कृत्वा एतस्मिन् विषये तत्र प्रयुक्तवान् यत् अत्र अपवादः न भवति, भूय प्रत्ययः ओर्देशे ठञ् इत्यस्य तत्र परत्वात् बाधकः न भवति इति अबाधत्वात् बाधकः भवति इति। कोपदा दणो कके कान्ताच्छ इत्यप्रच्छेदे तात्पर्यं वर्तते। कोपदात् अण् भवति इत्येतस्मात् अकान्तात् छ भवति विप्रतिषेधे। तो कोपदात् अण् भवति इत्यस्य अवकाशः नीलीलकः नैलीलकः। नीलीलक इति शब्दात् अण् प्रत्ययः कोपदात् अण् भवति, तो कोपदात् अण्। तो नीलीनकः, नीलीनक शब्दात् अण् प्रत्ययः सति नैलीनकः भवति। अनेकान्तात् अकेकान्तात् छ भवति इत्यस्य अवकाशः आहिरणकम्। आहिरणक इति शब्दः, तो छ प्रत्यय कृस्यते आरिहणकीयः इति भवति। अत्र ब्राह्मणक इति जनपदवाची शब्दः भवति, तत्र उभयोः प्राप्तिर्भवति, छ प्रत्ययस्य प्राप्तिर्भवति, अथ च तत्र अण् प्रत्ययस्य प्राप्तिर्भवति। तो अत्र छ प्रत्ययः भवति सर्वं प्रबाद्य, तेन ब्राह्मणकीयः इत्येव रूपं भविष्यति, ब्राह्मणकः इति रूपं भवति इति एतस्य तात्पर्यं वर्तते। अग्रे तावत् एवमेव वार्तिकं वर्तते धान्यो भूयश्च। धान्यो भूयश्च छ भवति विप्रतिषेधे। धन्वन शब्दात् अत्र भूय प्रत्ययस्य अवकाशः वर्तते। अत्र पारे धन्व इति शब्दः, तेन पारे धन्वकः इति रूपस्य सिद्ध्यति। छ इत्यस्य शालीयः मालीयः इत्यादि तत्र प्रयोगाः तत्र दत्ताः वर्तन्ते। अत्र आष्टक इति शब्दः वर्तते। आष्टकं नाम धन्वः, धन्व अर्थात धन्ववाची शब्दः वर्तते आष्टक शब्दः। तो अत्र छ प्रत्ययस्य प्राप्तिः वर्तते, अथ च भूय प्रत्ययस्य प्राप्तिः वर्तते। तत्र भूय प्रत्ययं प्रबाध्य अत्र छ प्रत्ययः भवति, तेन आष्टकीयः इति रूपं जायते इति भाष्यस्याय। अत्र वृद्धादेकान्तात् इति सूत्रेण अत्र छ प्रत्ययः भवति। अत्र धन्वन शब्दात् पारे मध्ये षष्ठ्या वा इत्यत्र अव्ययी भावात् अत्र पारे धन् इति शब्दः वर्तते। अनश्च इति नपुंसकात् अन्यत्र पक्षे अत्र टच् समासान्तः वर्तते, तेन पारे धन् इति शब्दः
निष्पद्यते इति पारिधान्यशब्दस्य विषये विचारः वर्तते। अग्रे तावत् तत्र बाधकं वार्तिकं वर्तते। नवाच्छस्य पुनर्वचनं छापवाद निवृत्त्यर्थम्, अर्थात अयं विप्रतिषेधः छ प्रत्यय विषये भूय प्रत्यय विषये न भवतु वदति। नव अर्थात् विप्रतिषेधः किं कारणं? छस्य पुनर्वचनं छापवाद निवृत्त्यर्थम्, अर्थात वृद्धाच्छ इति सूत्रेण एव छ प्रत्ययः सिद्धः आसीत्। पुनः अत्र वृद्धादकेतान्तात् इति सूत्रेण यः छ प्रत्ययस्य विधानम् अत्र चर्चितं, तस्य मुख्यं प्रयोजनं किम् अस्ति इति तावत् एतद् विचारणीय विषयः वर्तते। एतद् विषये अत्र भाष्यकारः कथयति तस्य पुनर्वचनम् एतत् प्रयोजनं, तस्य पुनर्वचनं वचने एतत् प्रयोजनं वर्तते। ये अन्ये तदपवादाः, अर्थात् वृद्धाच्छ इति सूत्रस्य ये अपवादाः प्राप्नुवन्ति तेषां बाधः स्यात्, अर्थात् तान् अपि अपवादत्वात् प्रभावात् छ प्रत्ययस्य विधानं स्यात्। एतदर्थमे वृद्धादकेकान्तात् इति सूत्रस्य अत्र कथनं वर्तते इति मुख्यं तात्पर्यं वर्तते। इत्येव सूचयति भाष्यकारः अत्र। तस्य पुनर्वचनम् एतत् ये अन्ये तदवादाः, अर्थात् वृद्धाच्छ इति सूत्र विहितस्य छ प्रत्ययस्य वादाः प्राप्नुवन्ति तेषां बाधनार्थम्। तो स यथैव अन्यान् तदवादान् बाधते एवं इमपि बाधिष्यते, अर्थात् अवादत्वैव अत्र छ प्रत्ययः स्यात्, परत्वात् बाधनस्य आवश्यकता नास्ति इति तात्पर्यं वर्तते एतस्य। एवं तत्र सम्यक्तया कुत्र परत्वं कुत्र परत्वे सति कथं विप्रतिषेधः भवति, अथ च कुत्र परत्वं नास्ति अववादत्वात् बाधनं भवति इति सर्वम् अत्र अत्यन्त सतर्कतया भगवान् भाष्यकारः व्यात्यप् इति सूत्रस्य प्रसंगे एतेषां समेषां विषयाणां विवेचनम् अत्र भगवता भाष्यकारेण विहितम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।